शाश्वतं तं भजे निर्गुणं देवदेवं महेशम्। न भावं न शब्दं न स्पर्शं न रूपं न गन्धं न रसं न चिन्मात्रकूपं सदा सर्ववेद्यं परं सत्यरूपं भजे विश्वनाथं शिवं ज्ञानमूलम्। न मन्त्रं न यन्त्रं न साधनं प्रवृत्तिं न ध्यानं न ध्यानं न पूजां प्रकृतिम् अचिन्त्यम् अनन्तं परं सत्यबोधं भजे मुक्तिदं विश्वनाथं सदाशिवम्। न हर्षं न विषादं न लोभं न मोहं न मानं न दर्पं न सङ्कल्पदोषं सदा नित्यमुक्तं परं ध्यानयोग्यं भजे शङ्करं